रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान् अस्थिमेधांसि पार्वती रक्तमज्जावसा मांसान् अस्थिमेधांसि पार्वती रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान् अस्थिमेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा पद्मावती पद्मकोशे कफे चूडामणिस्तथा अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसंधिषु ज्वालामुखी नखज्वालाम् अभेद्या सर्वसंधिषु शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसंधिषु शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मचारिणी अहंकारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यान समानो दानमेव च प्राणापानौ तथा व्यान समानो दानमेव च अहंकारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यान समानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी मार्गं क्षेमं करी रक्षेत् विजया सर्वतः स्थिता मार्गं क्षेमं करी रक्षेत् विजया सर्वतः स्थिता पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी मार्गं क्षेमं करी रक्षेत् विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मनः पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति कवचेनावृतो नित्यं यत्र यत्र हि गच्छति पदमेकं न गच्छेतु
यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् इदं तु देव्या कवचं देवानामपि दुर्लभम् त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोके चापराजितः दैवीकला भवेत् तस्य त्रैलोके चापराजितः यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोके चापराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषं स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा खेचराश्चैव जलजाश्चोपदेशिकाः भूचरा खेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा सहजा कुलजा माला डाकिनी शाकिनी तथा भूचरा खेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः अन्तरिक्षचरा घोरा
डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनातस्य कवचे हृदि संस्थिते मानोनतिर्भवेद्राज्ञः तेजो वृद्धिकरं परं मानोनतिर्भवेद्राज्ञः तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले मानोनतिर्भवेद्राज्ञः तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं यावद्भूमण्डलं धत्ते सशैलवनकाननं जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः इति श्रीवाराहपुराणे हरिहरब्रह्मविरचितं देव्या कवचं समाप्तम् ॐ श्रीजगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ।